ઓમ શ્રી કૃષ્ણાભ્યામ નમઃ. ચતુર્થ અધ્યાય જ્ઞાન કર્મ સંન્યાસ યોગ. શ્રી ભગવાન વાચ ઈમં વિવસ્વતે યોગમ પ્રોક્તવાનહં વ્યયમ વિવસ્વાન મનવે પ્રાહ મનોરીક્ષ્વા કવિબ્રવીત એવં પરંપરા પ્રાતમિમં રાજર્ષયો વિદુઃ સકાલેને મહતા યોગો નષ્ટ પરંતપ સ એવાયં મયાદ્ય યોગઃ પ્રોક્ત પુરાતનમ ભક્તોસી મે સખા ચેતિ રહસ્યમ એતદુત્તમम्. અર્જુનવાચ अपरं भवतो जन्म परं जन्म विवस्वत कथमेतद्विजानीयां त्वमादौ प्रोक्तवानिति. श्री भगवानवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप. अजोऽपि सन्नव्ययात्मा भूतानामीश्वरोऽपि शनं प्रकृतिं स्वामधिष्ठाय सम्भवाम्यात्ममायया. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्. परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्मसंस्थापनार्थाय सम्भवामि युगे युगे. जन्म कर्म च मे दिव्यमेवं यो वेत्ति तत्त्वतं त्यक्त्वा देहं पुनर्जन्मं नेति मामेति सोऽर्जुन. वीतरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पूता मद्भावमागता. ये यथा मां प्रबोधन्ते तथैव भजाम्यहम्. मम वर्तमानो वर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्त कर्मणां सिद्धिं यजन्त इह देवता. क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजां चातुर्वर्णमया सृष्टं गुणकर्मविभागशं तस्य कर्तारमपि मां विद्यकर्तारमव्ययम्. न मां कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां यो विजानाति कर्म भिन्न स बाध्यते. एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः परो कर्मेतस्मात् त्वं पूर्वे पूर्वतरं कृतं किं कर्मेति कवयोऽप्यत्र मोहिता. तते कर्म प्रवक्ष्यामि यज्ञात्वा मोक्षसे शुभात्. कर्मणो यपि बोद्धव्यं च विकर्मणम् अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः. कर्मण्यकर्म य पश्येद् कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्नं कुकर्म कृतं. यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिता ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः. त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयं कर्मण्यभिप्रवृतोऽपि नैव किञ्चित् करोति सः. निराशीयत चिदात्मा त्यक्त सर्वपरिग्रहं शारीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम्.
यद यदच्छालाभसन्तोष्टुं द्वन्द्वातीतो विमत्सरं समसिद्धावसिद्धौ च कुत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसं यज्ञायाचरत कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मेतेन गन्तव्यं ब्रह्म कर्म समाधिनां दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माज्ञावपरे यज्ञं यज्ञेनेवोपजूयति श्रोत्रादीनिन्द्रियाणन्ये संयमाग्निषु जूयति शब्दादीन् विषयानन्यम् इन्द्रियाग्निषु जूयति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नौ जूयति ज्ञानदीपिते द्रव्ययज्ञा तपोयज्ञा योगयज्ञा तथा परे स्वाध्यायज्ञानयज्ञाश्च यतयः संस्थितव्रता अपाने जूयति प्राणं प्राणयपानं तथा परे प्राणापानगतिरुदध्वा प्राणायामपरायणाम् अपरे नियताहारा प्राणानप्राणेषु जूयति सर्वेऽपि ते यज्ञविदो यज्ञक्षपितकल्मषाम् यज्ञशिष्टामृतभुजो यान्ति ब्रह्मसनातनम् नायं लोकोऽस्य यज्ञस्य कुतोऽन्यः कुरुषतम् एवं बहुविद्या यज्ञ विदता ब्रह्मणो मुखे कर्मज्ञान विद्येतान् सर्वानेवं ज्ञात्वा विमोक्षसे श्रेयान् द्रव्यमयाद्य ज्ञानयज्ञपरन्तपं सर्वकर्माखिलं पार्थं ज्ञाने परिसमाप्यते तद्विधि प्रणिपातेन परिप्रश्नेन सेवयाम् उपदेक्षन्ति ते ज्ञानं ज्ञानीन् तत्त्वदर्शिनम् यज्ज्ञात्वा न पुनर्मोहमेवं यास्यसि पाण्डवं येन भूतान्यशेषेण द्रक्ष्यस्यात्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पावकोत्तमम् सर्वज्ञानप्लवेनैवं वृजिनं सन्तरिष्यसि यथेथासि समेधोऽग्नि भस्मसात् कुरुते अर्जुनं ज्ञानाग्नि सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञाने सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परसंशयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिमचिरेणाधिगच्छति अज्ञश्चाश्रद्धानश्च संशयात्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसंयतकर्माणं ज्ञानसञ्छिन्नसंशयम् आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्माद् ज्ञानसम्भूतं यत्थं ज्ञानास्तिनात्मनं चित्त्वेनं संशयं योगमातिष्ठतिष्ठ भारत ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानकर्म योगसंन्यासयोगो चतुर्थोऽध्याय श्रीकृष्णार्पणमस्तु। ज्ञान की प्राप्ति, भक्ति की प्राप्ति, कर्म की प्राप्ति के लिए चतुर्थ अध्याय का पाठ करें। ज्ञान, भक्ति, कर्म की प्राप्ति अच्छी होगी, विवेक की प्राप्ति होगी। बहुत सारी गलत चीज़ों के प्रति आसक्ति है तो वो आसक्ति से हम मुक्त हो जाएंगे। हमारा अंतःकरण बहुत ही शुद्ध परिशुद्ध बनेगा और इंद्रिय
बलवान बनेगी, आत्मशक्ति बहुत ही तेजस्वी बनेगी। तो ये चतुर्थ अध्याय का पाठ करें, मंगल होगा। ओम नमो भगवते वासुदेव।